శ్రీ అష్టోత్తర శతనామవళి ఓం కళ్యాణే నమ్మ ఓం త్రిపురాయే ఓ लाय नमः ॐ मायाय नमः ॐ त्रिपुरसुन्दराय नमः ॐ सुन्दर्ये नमः ॐ सौभाग्यवते नमः ॐ क्लिङ्कार्ये नमः ॐ सर्वमङ्गलाय नमः ॐ ह्रीङ्कार्ये नमः ॐ स्कन्दजन्नन्ये नमः ॐ पराये नमः ॐ पञ्चदशाक्षर्ये नमः ॐ त्रैलोक्ये नमः ॐ मोहिन्ये नमः ॐ सर्वेश्वर्ये नमः ॐ सर्वरूपिण्ये नमः ॐ सर्वसंक्षोभिन्ये नमः ॐ पूर्णाय नमः ॐ नवमुद्रेश्वर्ये नमः ॐ शिवाय नमः ॐ अनङ्गकुसुमाख्याय नमः ॐ अनङ्गभुवनेश्वर्ये नमः ॐ नित्यक्लिन्नाय नमः ॐ मृत्योद्भवे नमः मोहिने नमः ॐ परमानन्दायै नमः ॐ कामेश्ये नमः ॐ तरुण्ये नमः ॐ कालाय नमः ॐ कलावते नमः ॐ भगवते नमः ॐ पद्मरागिण्ये नमः ॐ किरीटिन्ये नमः ॐ सौगन्धिन्ये नमः ॐ सरिध्वेन्ये नमः ॐ मन्त्रिण्ये नमः ॐ मन्त्ररूपिणे नमः ॐ तत्त्वत्रयाय नमः ॐ तत्त्वमयायै नमः ॐ सिद्धाय नमः ॐ त्रिपुरासिन्ये नमः ॐ श्रीमत्ये नमः ॐ महादेव्ये नमः ॐ कालिन्ये नमः ॐ परदेवताय नमः ॐ कैवल्यरेखायै नमः ॐ वशिन्ये नमः ॐ सर्वस्ये नमः ॐ सर्वमातृके नमः ॐ विष्णुस्वरूपिण्ये नमः ॐ देवमात्रे नमः ॐ ॐ पत्प्रदायिन्ये नमः ॐ आराधे नमः ॐ हिते नमः ॐ स्वादिष्टान्नचिक्राय नमः ॐ समाये नमः ॐ अज्ञाये नमः ॐ पद्मासनासीनाये नमः ॐ विशुद्धाये नमः ॐ स्थलयोगिन्ये नमः ॐ संस्थिताय नमः ॐ अष्टत्रिंशत्ये नमः ॐ कलामूर्ते नमः ॐ सुषुम्न्ये नमः ॐ चारुमध्यमे नमः ॐ योगीश्वरे नमः ॐ मुनिमुख्यधायिन्ये नमः ॐ परब्रह्मिण्ये नमः ॐ स्वस्वरूपिण्ये नमः ॐ चतुर्भुजे नमः ॐ चन्द्रचूडे नमः परानिन्ये नमः ॐ आगमरूपिणे नमः ॐ कारिण्ये नमः ॐ महाविद्ये नमः ॐ महाप्रणविने नमः ॐ मणवतन्त्ररूपिणे नमः ॐ भूतेश्वर्ये नमः ॐ भूतमये नमः ं पञ्चशाश्वतरूपिणी नमः ॐ षोडश्ये नमः ॐ महाभूते नमः ॐ कामाक्ष्ये नमः ॐ दलमातृके नमः ॐ आदारशक्यै नमः ॐ तरुण्ये नमः ॐ लक्ष्मी नमः ॐ त्रिपुरभैरव्ये नमः ॐ ओम... त्रिकोणमध्यमे नमः ॐ त्रितशायी नमः ॐ षट्कोनपुरवासिन्ये नमः ॐ नवकोनपुरावासिने नमः ॐ बिन्दुस्थलसंस्थिते नमः ॐ अघोरमन्त्रितपदभामिन्ये नमः ॐ भवरूपिणे नमः सङ्कर्षिणे नमः ॐ धात्री नमः ॐ कात्यायिन्ये नमः ॐ शिवन्ये सुलभे नमः ॐ दुर्लभे नमः ॐ शास्ये नमः ॐ शिकण्डिन्ये नमः ॐ पदाराध्ये नमः ॐ श्रीपादुके नमः चक्रसञ्चारिण्ये नमः ॐ त्रिपुराम्बिके नमः बाललीलाविनोदिने महात्रिपुरेशी भवान्ये शिवा शिवशक्त्यात्मिके